ओम हिरण्यवर्णां भरणीं सुवर्णरजतश्रियां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह स्वाहा ओम हिरण्यवर्णां भरणीं सुवर्णरजतश्रियां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह स्वाहा ओम हिरण्यवर्णां भरणीं सुवर्णरजतश्रियां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह स्वाहा ओम हिरण्यवर्णां भरणीं सुवर्णरजतश्रियां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह स्वाहा ओम हिरण्यवर्णां भरणीं सुवर्णरजतश्रियां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह स्वाहा ओम हिरण्यवर्णां भरणीं सुवर्णरजतश्रियां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह स्वाहा ओम हिरण्यवर्णां भरणीं सुवर्णरजतश्रियां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह स्वाहा ओम हिरण्यवर्णां भरणीं सुवर्णरजतश्रियां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह स्वाहा ओम हिरण्यवर्णां भरणीं सुवर्णरजतश्रियां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह स्वाहा ओम हिरण्यवर्णां भरणीं सुवर्णरजतश्रियां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह स्वाहा ओम हिरण्यवर्णां भरणीं सुवर्णरजतश्रियां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह स्वाहा ओम हिरण्यवर्णां भरणीं सुवर्णरजतश्रियां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह स्वाहा ओम हिरण्यवर्णां भरणीं सुवर्णरजतश्रियां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह स्वाहा ओम हिरण्यवर्णां भरणीं सुवर्णरजतश्रियां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह स्वाहा ओम हिरण्यवर्णां भरणीं सुवर्णरजतश्रियां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह स्वाहा ओम हिरण्यवर्णां भरणीं सुवर्णरजतश्रियां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह स्वाहा ओम हिरण्यवर्णां भरणीं सुवर्णरजतश्रियां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह स्वाहा ओम हिरण्यवर्णां भरणीं सुवर्णरजतश्रियां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह स्वाहा ओम हिरण्यवर्णां भरणीं सुवर्णरजतश्रियां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह स्वाहा ओम हिरण्यवर्णां भरणीं सुवर्णरजतश्रियां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह स्वाहा ओम हिरण्यवर्णां भरणीं सुवर्णरजतश्रियां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह स्वाहा ओम हिरण्यवर्णां भरणीं सुवर्णरजतश्रियां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह स्वाहा ओम हिरण्यवर्णां भरणीं सुवर्णरजतश्रियां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह स्वाहा ओम हिरण्यवर्णां भरणीं सुवर्णरजतश्रियां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह स्वाहा ओम हिरण्यवर्णां भरणीं सुवर्णरजतश्रियां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह स्वाहा ओम हिरण्यवर्णां भरणीं सुवर्णरजतश्रियां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह स्वाहा ओम हिरण्यवर्णां भरणीं सुवर्णरजतश्रियां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह स्वाहा ओम हिरण्यवर्णां भरणीं सुवर्णरजतश्रियां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह स्वाहा ओम हिरण्यवर्णां भरणीं सुवर्णरजतश्रियां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह स्वाहा ओम हिरण्यवर्णां भरणीं सुवर्णरजतश्रियां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह स्वाहा ओम हिरण्यवर्णां भरणीं सुवर्णरजतश्रियां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह स्वाहा ओम हिरण्यवर्णां भरणीं सुवर्णरजतश्रियां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह स्वाहा ओम हिरण्यवर्णां भरणीं सुवर्णरजतश्रियां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह स्वाहा ओम हिरण्यवर्णां भरणीं सुवर्णरजतश्रियां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह स्वाहा ओम हिरण्यवर्णां भरणीं सुवर्णरजतश्रियां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह स्वाहा ओम हिरण्यवर्णां भरणीं सुवर्णरजतश्रियां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह स्वाहा ओम हिरण्यवर्णां भरणीं सुवर्णरजतश्रियां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो
ममावः स्वाहा ॐ हिरण्यवर्णां हरिणं सुवर्णरजतश्रियां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणं सुवर्णरजतश्रियां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणं सुवर्णरजतश्रियां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणं सुवर्णरजतश्रियां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणं सुवर्णरजतश्रियां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणं सुवर्णरजतश्रियां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणं सुवर्णरजतश्रियां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणं सुवर्णरजतश्रियां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणं सुवर्णरजतश्रियां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणं सुवर्णरजतश्रियां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणं सुवर्णरजतश्रियां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणं सुवर्णरजतश्रियां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणं सुवर्णरजतश्रियां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणं सुवर्णरजतश्रियां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणं सुवर्णरजतश्रियां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणं सुवर्णरजतश्रियां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणं सुवर्णरजतश्रियां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणं सुवर्णरजतश्रियां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणं सुवर्णरजतश्रियां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणं सुवर्णरजतश्रियां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणं सुवर्णरजतश्रियां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणं सुवर्णरजतश्रियां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणं सुवर्णरजतश्रियां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणं सुवर्णरजतश्रियां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणं सुवर्णरजतश्रियां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणं सुवर्णरजतश्रियां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणं सुवर्णरजतश्रियां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणं सुवर्णरजतश्रियां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ममावः स्वाहा ॐ हिरण्यवर्णां हरिणं सुवर्णरजतश्रियां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणं सुवर्णरजतश्रियां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणं सुवर्णरजतश्रियां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणं सुवर्णरजतश्रियां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणं सुवर्णरजतश्रियां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणं सुवर्णरजतश्रियां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा स्वाहा ॐ हिरण्यवर्णां हरिणं सुवर्णरजतश्रियां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणं सुवर्णरजतश्रियां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणं सुवर्णरजतश्रियां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणं सुवर्णरजतश्रियां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणं सुवर्णरजतश्रियां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणं सुवर्णरजतश्रियां
चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्यां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्यां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्यां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्यां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्यां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्यां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्यां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्यां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्यां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्यां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्यां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्यां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्यां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्यां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्यां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्यां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्यां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्यां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्यां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्यां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्यां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्यां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्यां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्यां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्यां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्यां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्यां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्यां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्यां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्यां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्यां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्यां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्यां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्यां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्यां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्यां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्यां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्यां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्यां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्यां
चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणं सुवर्णरजतस्यां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणं सुवर्णरजतस्यां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणं सुवर्णरजतस्यां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणं सुवर्णरजतस्यां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणं सुवर्णरजतस्यां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणं सुवर्णरजतस्यां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणं सुवर्णरजतस्यां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणं सुवर्णरजतस्यां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणं सुवर्णरजतस्यां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणं सुवर्णरजतस्यां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणं सुवर्णरजतस्यां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणं सुवर्णरजतस्यां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणं सुवर्णरजतस्यां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणं सुवर्णरजतस्यां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणं सुवर्णरजतस्यां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणं सुवर्णरजतस्यां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणं सुवर्णरजतस्यां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणं सुवर्णरजतस्यां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणं सुवर्णरजतस्यां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणं सुवर्णरजतस्यां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणं सुवर्णरजतस्यां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणं सुवर्णरजतस्यां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणं सुवर्णरजतस्यां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणं सुवर्णरजतस्यां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणं सुवर्णरजतस्यां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणं सुवर्णरजतस्यां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणं सुवर्णरजतस्यां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणं सुवर्णरजतस्यां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणं सुवर्णरजतस्यां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणं सुवर्णरजतस्यां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणं सुवर्णरजतस्यां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणं सुवर्णरजतस्यां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणं सुवर्णरजतस्यां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणं सुवर्णरजतस्यां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणं सुवर्णरजतस्यां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणं सुवर्णरजतस्यां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणं सुवर्णरजतस्यां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणं सुवर्णरजतस्यां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणं सुवर्णरजतस्यां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणं सुवर्णरजतस्यां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो
ममावः स्वाहा ॐ हिरण्यवर्णां हरिणं सुवर्णरजतश्रयां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतश्रयां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतश्रयां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतश्रयां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतश्रयां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतश्रयां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतश्रयां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतश्रयां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतश्रयां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतश्रयां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतश्रयां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतश्रयां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतश्रयां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतश्रयां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतश्रयां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतश्रयां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतश्रयां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतश्रयां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतश्रयां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतश्रयां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतश्रयां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतश्रयां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतश्रयां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतश्रयां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतश्रयां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतश्रयां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतश्रयां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतश्रयां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतश्रयां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतश्रयां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतश्रयां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतश्रयां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतश्रयां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतश्रयां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतश्रयां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतश्रयां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतश्रयां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतश्रयां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतश्रयां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतश्रयां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा
ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्यां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्यां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्यां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्यां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्यां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्यां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्यां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्यां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्यां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्यां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्यां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्यां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्यां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्यां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्यां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्यां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्यां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्यां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्यां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्यां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्यां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्यां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्यां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्यां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्यां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्यां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्यां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्यां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्यां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्यां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्यां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्यां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्यां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्यां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्यां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्यां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्यां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्यां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्यां
चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतश्रियां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतश्रियां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतश्रियां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतश्रियां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतश्रियां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतश्रियां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतश्रियां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतश्रियां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतश्रियां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतश्रियां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतश्रियां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतश्रियां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतश्रियां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतश्रियां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतश्रियां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतश्रियां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतश्रियां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतश्रियां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतश्रियां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतश्रियां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतश्रियां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतश्रियां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतश्रियां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतश्रियां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतश्रियां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतश्रियां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतश्रियां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतश्रियां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतश्रियां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतश्रियां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतश्रियां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतश्रियां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतश्रियां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतश्रियां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतश्रियां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतश्रियां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतश्रियां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतश्रियां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतश्रियां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतश्रियां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतश्रियां
हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्यां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्यां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्यां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्यां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्यां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्यां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्यां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्यां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्यां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्यां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्यां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्यां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्यां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्यां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्यां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्यां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्यां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ रजतस्यां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्यां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्यां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्यां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्यां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्यां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्यां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्यां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्यां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्यां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्यां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्यां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्यां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्यां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्यां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्यां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्यां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्यां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्यां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्यां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्यां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्यां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्यां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्यां
चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां भरणीं सुवर्णरजतस्यां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां भरणीं सुवर्णरजतस्यां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां भरणीं सुवर्णरजतस्यां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां भरणीं सुवर्णरजतस्यां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां भरणीं सुवर्णरजतस्यां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां भरणीं सुवर्णरजतस्यां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां भरणीं सुवर्णरजतस्यां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां भरणीं सुवर्णरजतस्यां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां भरणीं सुवर्णरजतस्यां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां भरणीं सुवर्णरजतस्यां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा ॐ हिरण्यवर्णां भरणीं सुवर्णरजतस्यां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः स्वाहा